करमण्डलच्च सूत्रहस्ताम् अभयवरदहस्ताम् त्रिशूलहस्ताम् जलकपिलजटा विभ्रामरुदातूनाम् अमृतेन परिप्लुतम् दिव्यभोगसमाकुलम् दिग्देवता समावृतम् सुरासुरै नमस्कृत्य वृषभस्कन्ध समारूढम् उमा देहान्तधारिणम् नित्यं। तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ तत्पुरुषाय अश्वस्तामरुणतमभ्रुषु मङ्गलः। हे चैनकं दिक्षु स्थिता सहस्रशो वैशाखं निळयिमहे। असोजो वसरपति वृक्षाणां वसे नमः। नमो बोल आनंद। वाणिज्याय दक्षाणां पते नमः। नमः उच्चर घोषाय क्रन्दयते पत्तीनां पते।